నమస్కారం అండి. ఈరోజు ఖడ్గమాలలో లాస్ట్ పార్ట్ ఉంటుంది కదా, అది చెప్పుకుందాం. ఓకేనా? అంటే వాటి స్పెసిఫిక్ నేమ్స్ చెప్తే మీకు అర్థమవుతుందో లేదో అని చెప్పి ఫస్ట్ పార్ట్ లాస్ట్ పార్ట్ అని చెప్పి చెప్పుకుందాం. एषा विद्या महासिद्धिदायिनी स्मृतिमात्रतः अग्निवातमहाक्षोभे राजा राष्ट्रस्य विप्लवे लुण्ठने तस्करभये संग्रामे सलिलप्लवे समुद्रयानविक्षोभे भूतप्रेतादिके भये अपस्मारज्वरव्याधिमृत्युक्षामादिजे भये शाकिनी पूतनायक्षरक्ष कूष्माण्डजे भये मित्रभेदे ग्रहभये व्यसनेष्वाभिचारिके अन्येष्वपि च दोषेषु मालामन्त्रं स्मरेन्नरः सर्वोपद्रवनिर्मुक्तः साक्षात् शिवमयो भवेत् आपत्काले नित्यपूजां विस्तारात् कर्तुमारभेत् एकवारं जपध्यानं सर्वपूजाफलं लभेत् नवावर्णदेवीनां ललितायामहौजसः एकत्र गणनारूपो वेदवेदाङ्गगोचरः सर्वागमरहस्यार्धस्मरणात् पापनाशिनी ललिताया महेशान्या माला विद्या महीयसी नरवश्यं नरेन्द्राणां वश्यं नारीव शङ्करम् अणिमादिगुणैश्वर्यं रञ्जनं पापभञ्जनं तत्तदावरणस्थायि देवतावृन्दमन्त्रकं मालामन्त्रं परङ्गुह्यं परन्धाम प्रकीर्तितं शक्तिमाला पञ्चधा स्यात् शिवमाला च तादृशी तस्मात् गोप्यतरात् गोप्यं रहस्यं भुक्तिमुक्तिदम् इति श्रीवामकेश्वरतन्त्रे उमामहेश्वरसंवादे श्रीदेवी खड्गमाला स्तोत्ररत्नं सम्पूर्णम्। ओम श्रीमात्रे नमः।